इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। केन्द्रीय गृहमन्त्रिणा अमितशाहेन डॉक्टर भीमराव अम्बेडकर वर्यस्य अवमानना कृतेति व्याजेन कृतविपक्षीणां कोलाहलेन अद्यापि संसदः सदनद्वयोः कार्यजातम् आदिवसं स्थगितम्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अम्बेडकर वर्यस्य अवमाननेति प्रकरणे गृहमन्त्रिणः पक्षं स्वीकुर्वता कांग्रेसदलस्योपरि प्रतिप्रहारो विहितः। राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः चीनदेशेन सह संवादाय बीजिंग नगरे अस्ति, यत्र सः चीनदेशस्य विदेशमन्त्रिणा वांग यी इत्यनेन सह महत्वपूर्णेषु द्विपक्षीयविषयेषु चर्चां विधास्यति। भारतस्य पूर्ण क्रिकेट क्रीडकः रविचन्द्रन अश्विनः अन्ताराष्ट्रिय क्रिकेट क्रीडायाः संन्यासस्य घोषणां कृतवान्। अपि च क्रिकेट क्रीडायां ब्रिस्बेन नगरस्य गावायां बॉर्डर गावस्कर ट्रॉफीति क्रीडायाः तृतीया क्रीडा वर्षायाः कारणेन नाटकीयतया अनिर्णीता जाता। अथ वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्रिणा अमितशाहेन डॉक्टर भीमराव अम्बेडकर वर्यस्य अवमानना कृतेति व्याजेन कृतविपक्षीणां कोलाहलेन अद्यापि संसदः सदनद्वयोः कार्यजातम् आदिवसं स्थगितम्। विपक्षस्य व्यवहारे स्वकीयाम् आपत्तिं प्रकटयन् संसदीय कार्यमन्त्री अर्जुन राम मेघवालः उक्तवान् यत् बाबा साहब का अपमान करने वाले लोग हैं और हम बाबा साहब का सम्मान करने वाले लोग हैं। जो उस हाउस में, जो राज्यसभा में माननीय गृह मंत्री जी ने जो जवाब दिया था, जो संविधान की 75 साल की यात्रा पर उस हाउस की बात, और अब ये बाबा साहब के चित्र लेकर के आ रहे हैं। ये बाबा साहब का अपमान करने वाली पार्टी आज मजबूर हुई है, क्योंकि नरेंद्र मोदी जी ने बाबा साहब के 5 तीर्थ स्थान बनाए हैं। बाबा साहब का नाम स्वर्ण अक्षरों में लिखा जाने लगा है, लोग बाबा साहब का नाम लेने लगे हैं, तो मजबूरी में ये बाबा साहब का नाम ले रहे हैं। लोकसभायां यदा सदस्याः द्विवादने प्रथमस्थगनानन्तरं पुनः सम्मिलिताः अभवन् तदा नैके विपक्षी सदस्याः गृहमन्त्रिणः क्षमायाचनां याचन्तः उद्घोषवन्तः अभवन्। तदनन्तरम् आदिवसं सभा स्थगिता जातेति पीठासीनाधिकारिणा घोषिता। तथैव हि राज्यसभायामपि अभवत्, येन राज्यसभाध्यक्षेण श्री जगदीप धनखड़ेन राज्यसभा पूर्णदिवसाय स्थगिता। प्रधानमन्त्रिणा नरेन्द्रमोदिना अम्बेडकर वर्यस्य अवमाननेति प्रकरणे गृहमन्त्रिणः पक्षं स्वीकुर्वता कांग्रेसदलस्योपरि प्रतिप्रहारो विहितः। तेनोक्तं यत् श्री शाहः अम्बेडकर वर्यस्य अवमाननां न करोति स्म, अपितु कांग्रेसदलस्य कृष्णैतिह्यं प्रकटयति स्म। सः आरोपितवान् यत् कांग्रेसदलं गृहमन्त्रिणः उक्तिभिः तथ्यैश्च पूर्णतः स्तब्धमस्ति। अस्मादेव कारणात् तद्दलं सम्प्रति नाट्यम् अभिनयतीति। राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः चीनदेशेन सह संवादाय बीजिंग नगरे अस्ति, यत्र सः चीनदेशस्य विदेशमन्त्रिणा वांग यी इत्यनेन सह महत्वपूर्णेषु द्विपक्षीयविषयेषु चर्चां विधास्यति। एतेषु विषयेषु प्रामुख्यं वास्तविक नियन्त्रणरेखायां शान्तिसौहार्दयोः सुस्थापनेन सह द्विपक्षीयसम्बन्धानां पुनर्स्थापनमस्ति। यद्धि पूर्वी लद्दाख क्षेत्रे सैन्यगतिरोधत्वात् गत 4 वर्षेभ्यः बाधितोऽस्ति। श्री डोभालः भारतीय प्रतिनिधिमण्डलस्य नेतृत्वं कुर्वन् विशेषप्रतिनिधीनां 23तमायां चर्चायां भागग्रहणाय बीजिंग नगरं सम्प्राप्तोऽस्ति। चर्चैषा 5 वर्षानन्तरं समारभते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना अद्य निगदितं यत् अण्डमान निकोबार
द्वीपानां नामानि राष्ट्रनायकानां नाम्नि प्रतिस्थापनम् एतत् सुनिश्चयति यत् राष्ट्रं प्रति कृत तेषां सेवाः भावि नागरिकाः सश्रद्धया स्मरेयुः इति सामाजिक प्रसार तन्त्रजाले सन्देशमेकं सम्प्रसारयन् प्रधानमन्त्री उक्तवान् यत् यानि राष्ट्राणि स्वमूलैः सह सम्बद्धानि भवन्ति तानि राष्ट्राणि विकासे सुराष्ट्रनिर्माणे च अग्रे गच्छन्ति। प्रधानमन्त्रिणा उक्तं यत् एतत् राष्ट्रस्य स्वातन्त्र्यवीराणां तेषां पुण्यस्मृतजनानां स्मृतेः संरक्षणस्य सम्मानस्य च राष्ट्रकृत महत्प्रयासस्य भागभूतमस्ति यैः अस्मद्देशस्य उपरि अप्रौञ्छ्यं टङ्कणं टङ्कितम्। महाकुम्भमेलापके यात्रिणां कृते निःशुल्क रेलयात्रायाः अनुमतिः भविष्यतीत्यस्मिन् विषये अद्य सर्वकारेण वार्तावाहिन्याः वार्तापत्राणां च अपुष्टाः वार्ताः खण्डिताः। रेलमन्त्रालयेन एकस्मिन् वक्तव्ये उक्तं यत् भारतीय रेलविभागः एतेषाम् अपुष्टवार्तानां खण्डनं करोति। प्रसारिताः वार्ताः सर्वथा निराधाराः भ्रामिकाश्च सन्तीति। भारतीय प्रतिभूति विनिमय मण्डलेन सेबी इत्यनेन अनिवार्यं कृतं यत् निवेश परामर्शदाता भवितुम् इच्छुकः कोऽपि जनः निवेश परामर्श विनिमय 13/2000 इत्यन्तर्गतं योग्यः पञ्जीकृतश्च भवितुमर्हतीति। सेबी इत्यनेन भौमवासरे भारते निवेश परामर्शदातॄणां कृते मानदण्डान् कठिनीकर्तुं प्रस्तावितानि संशोधनानि प्रकाशितानि। संशोधने निवेश परामर्श प्रदाने AI इत्यस्य उपयोगस्य विषयेपि उक्तमस्ति। इमानि संशोधनानि ग्राहकदत्तांशस्य सुरक्षा, गोपनीयता, अखण्डता च प्रदत्त परामर्शस्य स्पष्टता विषये च निवेश परामर्शदातॄणाम् उपरि उत्तरदायित्वं प्रतिस्थापयन्ति। निर्वाचन आयोगेन अद्य आगामि वर्षस्य आरम्भे दिल्ली विधानसभा निर्वाचनस्य सज्जतायाः विषये उपवेशनं कृतम्। आयोगेन दिल्ली मुख्य निर्वाचन पदाधिकारिभिः आरक्षि प्रशासन पदाधिकारिभिः सह संवादो विहितः। 70 सदस्यात्मिकायाः दिल्ली विधानसभायाः कार्यकालः आगामि वर्षस्य फरवरी मासस्य 23 दिनाङ्के समाप्तिं याति। निर्वाचनस्य घोषणायाः पूर्वमेव शासनारूढः आपदलं सर्वेषां विधानसभासनानां कृते प्रत्याशिनः नामानि प्रकाशितवत्। कांग्रेसदलेन निर्वाचनाय 21 प्रत्याशिनां नामानि घोषितानि। भाजपादलेन अधुनापि स्वकीयानां प्रत्याशिनां नामानि न घोषितानि। भारतस्य ऋतुविज्ञानविभागेन IMD इत्यनेन आगामिषु 5 वा 7 दिवसेषु सम्पूर्णे उत्तरभारते शीततरङ्गस्य स्थितिः स्थास्यतीति पूर्वानुमानं कृतमस्ति। एतादृशीनां ऋतुस्थितीनां प्रसारार्थं नूतनः पश्चिमविक्षोभः निम्नस्तरीयः प्रेरितः चक्रवातीयः सञ्चारश्च कारणमस्ति। आकाशवाण्या सह वार्तालापं कुर्वन्ती IMD इत्यस्य वैज्ञानिका सोमा सेन रायः प्रोक्तवती यत् उत्तर पश्चिम मध्य भारतस्य केषुचित् भागेषु न्यूनतमं तापमानं किञ्चित् अपचितुमपि शक्नोति इति। ईस्टर्ली विंड्स आपका पूरा नॉर्थ इंडिया में आ रही है। ईस्टर्ली विंड्स के कारण टेम्परेचर कल के मुकाबले आज थोड़ा सा बढ़ी है। तो पश्चिमी राजस्थान में 2 से 4 डिग्री का फॉल हुआ है। बाकी पूरा नॉर्थ इंडिया में टेम्परेचर थोड़ा सा बढ़ा है। अन्ते क्रीडावार्ताः। क्रिकेट क्रीडायां ब्रिस्बेन नगरस्य गावायां बॉर्डर गावस्कर ट्रॉफी इति क्रीडायाः तृतीया क्रीडा वर्षायाः कारणेन नाटकीयतया अनिर्णीता जाता। पञ्चक्रीडा शृङ्खलायां सम्प्रति एकैकं द्वन्द्वं विजित्य उभे दले समाने स्तः। अग्रिमा निकषस्पर्धा मेलबोर्न नगरे डिसेम्बर मासस्य 26 दिनाङ्कतः आरप्स्यते। अस्याः अनिर्णीतनिकष क्रिकेट क्रीडायाः अनन्तरं भारतस्य पूर्ण क्रिकेट क्रीडकः रविचन्द्रन अश्विनः अन्ताराष्ट्रिय क्रिकेट क्रीडायाः संन्यासस्य घोषणां कृतवान् इति वार्ताः।